श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डम् 11 सर्गः। रामस्य वचनं श्रुत्वा हर्षैः पौरुषवर्धनं सुग्रीवः पूजयांश्चक्रे राघवं प्रशंस च असंशयं प्रज्वलितैः तीक्ष्णैः मर्म अतिगैः शरैः त्वं दहेः कुपितः लोकान् युगान्तैव भास्करः वालिनः पौरुषं यत्तद् यच्च वीर्यं धृतिश्चया तन्मम एकमनाः श्रुत्वा विदत्स्व यद् अनन्तरं समुद्रात् पश्चिमात् पूर्वं दक्षिणात् अपि च उत्तरं क्रामति अनुदिते सूर्ये वाली व्यपगतक्लमः अग्राणि आरुह्य शैलानां शिखराणि महान्ति अपि ऊर्ध्वम् उत्पात्य तरसा प्रतिगृह्णाति वीर्यवान् बहवः सारवन्तश्च वनेषु विविधा द्रुमाः वालिना तरसा भग्नाः बलं प्रथयता आत्मनः महिषः दुन्दुभिर्नाम कैलासशिखरप्रभः बलं नागसहस्रस्य धारयामास वीर्यवान् स वीर्य उत्सेकदुष्टात्मा वरदानेन मोहितः जगाम समहाकायः समुद्रं सरितां पतिम् ऊर्मिमन्तम् अतिक्रम्य सागरं रत्नसञ्चयं मम युद्धं प्रयच्छ इति तम् उवाच महार्णवं ततः समुद्रः धर्मात्मा समुत्थाय महाबलः अब्रवीत् वचनं राजन् असुरं कालचोदितं समर्थो न अस्मि ते दातुं युद्धं यद्युद्धविशारद श्रूयतां तु अभिदास्यामि यस्ते युद्धं प्रदास्यति शैलराजः महारण्ये तपस्वी शरणं परं शङ्करश्वशुरः नाम्ना हिमवान् इति विश्रुतः प्रस्रवणोपेतः बहुकन्दरनिर्जरः स समर्थः तव प्रीतिम् अतुलां कर्तुम् अर्हति तं भीतम् इति विज्ञाय समुद्रम् असुरोत्तमः हिमवत् वनमागम्य छापाति इव च्युतः ततः तस्य गिरेः श्वेता गजेन्द्रप्रतिमाः शिलाः चिक्षेप बहुधा भूमौ दुन्दुभिः विननाद च ततः श्वेताम्बुद आकारः सौम्य प्रीतिकर आकृतिः हिमवान् अब्रवीत् वाक्यं स्व एव शिखरे स्थितः क्लेष्टुम् अर्हसि मां न त्वं दुन्दुभे धर्मवत्सल रणकर्मसु अकुशलः तपस्वी शरणः हि अहं तस्य तद्वचनं श्रुत्वा गिरिराजस्य धीमतः उवाच दुन्दुभिः वाक्यं क्रोधात् संरक्तलोचनः यदि युद्धे असमर्थः त्वं मद्भयात् वा निरुद्यमः तम् आचक्ष्व प्रदद्यात् मे यो हि युद्धं युत्सतः हिमवान् अब्रवीत् वाक्यं श्रुत्वा वाक्यविशारदः अनुक्तपूर्वं धर्मात्मा क्रोधात् तम् असुरोत्तमं वाली नाम महाप्राज्ञः शक्रपुत्रः प्रतापवान् अद्यास्ते वानरः श्रीमान् किष्किन्धामतुलप्रभा स समर्थः महाप्राज्ञः तव युद्धविशारदः द्वन्द्वयुद्धं स दातुं ते नमुचेः इव अभासवः तं शीघ्रमभिगच्छ त्वं यदि युद्धम् इह इच्छसि स हि दुर्मर्षेणः नित्यं शूरः समरकर्मणि श्रुत्वा हिमवतः वाक्यं कोपाविष्टः स दुन्दुभिः जगामतां पुरीं तस्य किष्किन्धां वालिनः तदा धारयन् माहिषं रूपं तीक्ष्णशृङ्गः भयावहः प्रावृषीव महामेघः तोयपूर्णः नभस्थले ततस्तु द्वारम् आगम्य किष्किन्धायाः महाबलः ननर्दकम्पयन् भूमिं दुन्दुभि यथा समीपजान् द्रुमान् भञ्जन् वसुधां धारयन् कुरैः विषाणेन उल्लिखन् दर्पात् तद्वारं द्विरदः यथा अन्तःपुरगतः बाली श्रुत्वा शब्दम् अमर्षणः निष्पपात सहस्रीभिः ताराभिः इव चन्द्रमा मितं व्यक्ताक्षरपदं तमुवाच स दुन्दुभिं हरीणाम् ईश्वरः वाली सर्वेषामनचारिणा किमर्थं नगरद्वारम् इदं रुद्वा विनर्दसे दुन्दुभे विदितः मे असि रक्ष प्राणान् महाबल तस्य तद्वचनं श्रुत्वा वानरेन्द्रस्य धीमतः उवाच दुन्दुभिः वाक्यं क्रोधात् संरक्तलोचनः न त्वं त्रिसन्निधौ वीरवचनं वक्तुमर्हसि मम युद्धं प्रयच्छ अद्य ततो ज्ञास्यामि ते बलम् अथवा धारयिष्यामि क्रोधम् अद्य निशाम् इमाम् गृह्यताम् उदयः स्वैरं कामभोगेषु वानर दीयतां सम्प्रदानं च परिष्वज्य च वानरान् सर्वशाखा मृगेन्द्रः त्वं संसादय
सुहृज्जनं सुदृष्टां कुरु किष्किन्दां कुरुष्व आत्मसमं पुरे क्रीडस्व च समं श्रीभिः अहं ते दर्पशासनः यो हि मत्तं प्रमत्तं वा भग्नं वा रहितं कृशं हन्यात् सह भ्रूणः लोके त्वद्विदं मदमोहितं स प्रहस्य अब्रवीत् मन्दं क्रोधात्तम् असुरेश्वरं विसृज्यताः स्त्रियः सर्वाः तारा प्रभृतिकाः तदा मत्तः अयम् इति मा मंस्ता यदि भीतः असि संयुगे मदो अयं संप्रहारे अस्मिन् वीरपानं समर्थ्यताम् तमेव मुक्त्वा संक्रुद्धः मालामुच्छिप्य काञ्चनीं पित्रा दत्तां महेन्द्रेण युद्धाय व्यवस्थिष्ठत विषाणयोः गृहीत्वा तं दुन्दुभिं गिरिसन्निभम् आविद्यत तदा वाली विनदन् कपिकुञ्जरः बलात् व्यापादयां चक्रे ननर्द च महास्वनं श्रोत्राभ्याम् अथ रक्तं तु तस्य शुश्राव पात्यतः तयोः तु क्रोधसम्भ्रमात् परस्परजयैषिनोः युद्धं समभवद्घोरं दुन्दुभेः वालिनः तदा अयुध्यत तदा वाली शक्रतुल्यपराक्रमः मुष्टिभिः जानुभिः पद्भिः शिलाभिः पादपैस्तदा परस्परं ज्ञतः तत्र वानर असुरयोः तदा आसीत् हीनः असुरः युद्धे शक्रसूनुः व्यवर्धत तं तु दुन्दुभिम् उद्यम्य धरण्याम् अभ्यपातयत् युद्धे प्राणहरे तस्मिन् निष्पिष्टः दुन्दुभिस्तथा स्रोतोभ्यः बहुरक्तं तु तस्य शुश्रावपात्यतः पपात च महाबाहुः क्षितौ पञ्चत्वम् आगतः तं तोलयित्वा बाहुभ्यां गतसत्त्वम् अचेतनं चिक्षेप वेगवान् वाली वेगेन एकेन योजनं तस्य वेगपरिविद्धस्य वक्त्रात् शतजबिन्दवः प्रपेतुः मारुत उत्क्षिप्ताः मतङ्गस्य आश्रमं प्रति तान् दृष्ट्वा पतितान् तत्र मुनिः शोणितविप्रुषः क्रुद्धः तस्य महाभाग चिन्तयामास को नु अयं येन अहं सहसा स्पृष्टः शोणितेन दुरात्मना को अयं दुरात्मा दुर्बुद्धिः अकृतात्मा च बालिशः इत्युक्त्वा स विनिष्क्रम्य ददृशे मुनिसत्तमः महिषं पर्वत आकारं गत असुं पतितं भुवि स तु विज्ञाय तपसा वानरेण कृतं हि तत् उत्ससर्ज महाशापं क्षेप्तारं वानरं प्रति इह तेन अप्रवेष्टव्यं प्रविष्टस्य वधो भवेत् वनं मत्संशयं येन दूषितं रुधिरस्रवैः क्षिपता पादपाश्च इमे संभग्नाश्च आसुरीं तनुं समन्तादाश्रमं पूर्णं योजनं मामकं यदि आगमिष्यति दुर्बुद्धिः व्यक्तं स न भविष्यति ये च अस्य सचिवाः केचित् संश्रिताः मामकं वनं न च तैः इह वस्तव्यं श्रुत्वा यान्तो यथा सुखं ते अपि वा यदि तिष्ठन्ति शपिष्ये तानपि ध्रुवं वने अस्मिन् मामके नित्यं पुत्रवत् परिरक्षते पत्र अंकुर विनाशाय फलमूल अभावाय च दिवसश्च अद्य मर्यादा यं द्रष्टा श्वः अस्मि वानरम् बहुवर्षसहस्राणि स वै शैलः भविष्यति ततस्ते वानराः श्रुत्वा गिरिं मुनिसमीरितां निश्चक्रमुः वनात् तस्मात् तान् दृष्ट्वा वालिः अब्रवीत् किं भवन्तः समस्ताश्च मतङ्गवनवासिनः मत्समीपमनुप्राप्ताः अपि स्वस्तीव नौकसां ततस्ते कारणं सर्वं तदा शापं च वालिनः शशंसुः वानराः सर्वे वालिने हेममालिने एतत् श्रुत्वा तदा वाली वचनं वानर ईरितं सः महर्षिः समासाद्य याचते स्म कृताञ्जलिः महर्षिः तम् अनादृत्य प्रविवेश आश्रमं प्रति
शापधारणा भीतः तो वाली विह्वलतां गतः। ततः शापभयाद् भीतः ऋष्यमूकं महागिरिं प्रवेष्टुं न इच्छति हरिः द्रष्टुं वापि नरेश्वर। तस्य अप्रवेशं ज्ञात्वा अहम् इदं राम महावनं विचरामि। सः अमात्यः विषादेन विवर्जितः। एषः अस्ति निचयः तस्य दुन्दुभेः सम्प्रकाशते। वीर्य उत्सेकात् निरस्तस्य गिरिकूटनिभो महान्। इमे च विपुलाकाशालाः सप्तशाखा अवलम्बिनः। यत्र एकं घटते वाली निष्पत्रयितुम् ओजसा। एतद् अस्य असमं वीर्यं मया राम प्रकाशितं। कथं तं वालिनं हन्तुं समरे सच्यसे नृप। तथा ब्रुवाणं सुग्रीवं प्रहसन् लक्ष्मणः अब्रवीत्। कस्मिन् कर्मणि निर्वृत्ते श्रद्धया वालिनः वधम्। तम् उवाच अथ सुग्रीवः सप्तसालान् इमान् पुरा। एकशः वाली विव्याध अथ स च असकृत्। रामः निर्धारयेद् येषां बाणेन एकेन च द्रुमं। वालिनं निहतं मन्ये दृष्ट्वा रामस्य विक्रमम्। हतस्य महिषस्य अस्ति पादेन एकेन लक्ष्मणा उद्यम्य प्रक्षिपेत् चापि तरसा द्वे धनुष्यते। एवमुक्त्वा तु सुग्रीवः रामं रक्तान्तलोचनं ध्यात्वा मुहूर्तं काकुस्तं पुनरेव वचो अब्रवीत्। शूरश्च शूरमाणी च प्रख्यातबलपौरुषः बलवान् वानरः वाली संयुगेषु अपराजितः। दृश्यन्ते च अस्य कर्माणि दुष्कराणि सुरैरपि। यानि सञ्चिन्त्य भीतः अहं ऋष्यमूकम् उपाश्रितः। तम् अजय्यम् अदृश्यं च वानरेन्द्रम् अमर्शनं विचिन्तयन् न मुञ्चामि ऋष्यमूकम् अमुं तु अहम्। उद्विग्नः शङ्कितश्च अहं विचरामि महावने अनुरक्तैः सह अमात्यैः हनुमत्प्रमुखैः वरैः। उपलब्धं च मे श्लाघ्यं सन्मित्रं मित्रवत्सल। त्वामहं पुरुषव्याघ्र हिमवन्तमिव आश्रितः। किं तु तस्य बलज्ञो अहं दुर्भ्रातुः बलशालिनः। अप्रत्यक्षं च तु मे वीर्यं समरे तव राघव। न खलु अहं त्वां तुलये न अवमन्ये न भीषये। कर्मभिः तस्य भीमैश्च कार्तर्यं जनितं मम। कामं राघवते वाणी प्रमाणं धैर्यमाकृतिः। सूचयन्ति परं तेजः भस्मच्छन्नाम् इव अनलं। तस्य तद्वचनं श्रुत्वा सुग्रीवस्य महात्मनः स्मितपूर्वमतो रामः प्रत्युवाच हरिं प्रति। यदि न प्रत्ययः अस्मासु विक्रमे तव वानर प्रत्ययं समरे श्लाघ्यम् अहम् उत्पादयामि ते। एवमुक्त्वा तु सुग्रीवं सान्त्वयन् लक्ष्मण अग्रजः राघवः दुन्दुभेः कायं पाद अङ्गुष्ठेन लीलया तोलयित्वा महाबाहुः चिक्षेप दशयोजनम्। असुरस्य तनुं शुष्कां पादाङ्गुष्ठेन वीर्यवान्। क्षिप्तं दृष्ट्वा ततः कायं सुग्रीवः पुनरब्रवीत् लक्ष्मणस्य अग्रतः रामं तपन्तम् इव भास्करं। हरीणाम् अग्रतः वीरम् इदं वचनम् अर्थवत्। आर्द्रः स मांसः प्रत्यग्रह क्षिप्तः कायपुरासखे। परिश्रान्तेन मत्तेन भ्रात्रा मे वालिना तदा लघुः सम्प्रति मांसः तृणभूतश्च राघव। क्षिप्त एवं प्रकर्षेण भवता रघुनन्दन न अत्र शक्यं बलं ज्ञातुं तव वा तस्य वा अधिकम्। आर्द्रं शुष्कम् इति एतत् सुमहत् राघव अन्तरं। स एव संशयः तव तस्य च यद्बलं। सालं एकं विनिर्भिद्य भवेद् व्यक्तिः बलाबले। कृत्वा एतत् कार्मुकं सज्यं हस्तिहस्तम् इव आततम्। आकर्णपूर्णमायम्य विसृजस्व महाशरम्। इमं हि सालं प्रहितः त्वया शरः न संशयो अत्र अस्ति विदारयिष्यति। अलं विमर्शेन मम प्रियं ध्रुवं कुरुष्व राजन् प्रतिशापितो मया। यथा हि तेजस्सु वरं सदा रविः यथा हि शैलः हिमवान् महा अदृशु यथा चतुष्पात्सु स केसरी वरः तथा नराणाम् असि विक्रमे वरः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 11 सर्गः।
श्री सीतारामाभ्यां नमः। 12 सर्गः। एतच्च वचनं श्रुत्वा सुग्रीवस्य सुभाषितं प्रत्ययार्थं महातेजा रामो जग्राहकार्मुकं स गृहीत्वा धनुर्घोरं शरम् एकं च मानदः सालमुद्दिश्य चिक्षेप पूरयन् स रवैः दिशः स विसृष्टो बलवता बाणः स्वर्णपरिष्कृतः भित्त्वा सालान् गिरिप्रस्थं सप्तं भूमिं विवेशः सायकस्तो मुहूर्तेन सालान् भित्त्वा महाजवः निष्पत्य च पुनस्तूर्णं तमेव प्रविवेशः तान् दृष्ट्वा सप्त निर्भिन्नान् सालान् वानरपुङ्गवः रामस्य शरवेगेन विस्मयं परमं गतः स मूर्ध्ना न्यपतद्भूमौ प्रलम्बीकृतभूषणः सुग्रीवः परमप्रीतः राघवाय कृत अञ्जलिः इदं च उवाच धर्मज्ञं कर्मणा तेन हर्षितः रामं सर्व अस्त्रविदुषां श्रेष्ठं शूरम् अवस्थितं स इन्द्रान् अपि सुरान् सर्वान् त्वं बाणैः पुरुषर्षभ समर्थः समरे हन्तुं किं पुनर्वालिनं प्रभो येन सप्तमहासालाः गिरिर्भूमिश्च धारिताः बाणेन एकेन काकुत्स्थातातो ते कः रण अग्रतः अद्य मे विगतः शोकः प्रीतिः अद्य परा मम सुहृदं त्वां सम् आसाद्य महेन्द्रवरुणोपमं तम् अद्य एव प्रियार्थं मे वैरिणं भ्रातृरूपिणं वालिनं जहिकाकुत्स्था मया बद्धः अयमञ्जलिः ततो रामः परिष्वज्य सुग्रीवं प्रियदर्शनं प्रत्युवाच महाप्राज्ञः लक्ष्मण अनुगतं वचः अस्मात् गच्छाम किष्किन्धां क्षिप्रं गच्छतोमग्रतः गत्वा च आह्वय सुग्रीव वालिनं भ्रातृगन्धिनं सर्वे ते त्वरितं गत्वा किष्किन्धां वालिनः पुरीं वृक्षैः आत्मानमावृत्य हि अतिष्ठन् गहने वने सुग्रीवो अपि अनदद्घोरं वालिनः आह्वानकारणात् गाढं परिहितो वेगात् नादैः बिन्दन्निव अम्बरं तं श्रुत्वा निनदं भ्रातुः क्रुद्धः वाली महाबलः निष्पपात सुसंरब्धः भास्करः अस्ततटादिव ततः सूतुमुलं युद्धं वालिसुग्रीवयोः अभूत् गगने ग्रहयोः घोरं बुध अङ्गारकयोः इव तलैः अशनिकल्पैश्च वज्रकल्पैश्च मुष्टिभिः जग्नतुः समरे अन्योन्यं भ्रातरौ क्रोधमूर्छितौ ततो रामः धनुष्पाणिः तौ उभौ समुदैक्षत अन्योन्यसदृशौ वीरौ उभौ देवौ इव अश्विनौ यन्न अवगच्छत् सुग्रीवं वालिनं वापि राघवः ततो न कृतवान् बुद्धिं मोक्तुम् अन्तकरं शरम् एतस्मिन्नन्तरे भग्नः सुग्रीवः तेन वालिना अपश्यन् राघवं नाथं ऋष्यमूकं प्रदुद्रुवे क्लान्तः रुधिरसिक्ताङ्गः प्रहारैः जर्जरीकृतः वालिना अभिद्रुतः क्रोधात् प्रविवेश महावनं तं प्रविष्टं वनं दृष्ट्वा वाली शापभयात् ततः मुक्तः हि असि त्वम् इत्युक्त्वा स निवृत्तः महाबलः राघवो अपि सह भ्रात्रा सह चैव हनूमता तदेव वनमागच्छत् सुग्रीवः यत्र वानरः संसमीक्ष्य आगतं रामं सुग्रीवः सह लक्ष्मणं ह्रीमान् दीनमुवाच इदं वसुधाम् अवलोकयन् आह्वयस्व इति माम् उक्त्वा दर्शयित्वा च विक्रमं वैरिणा घातयित्वा च किम् इदानीं त्वया कृतं तामेव वेळां वक्तव्यं त्वया राघव तत्त्वतः वालिनं न निहन्मि इति ततो न अहम् इतः व्रजे तस्य चैवं ब्रुवाणस्य सुग्रीवस्य महात्मनः करुणं दीनया वाचा राघवः पुनरब्रवीत् सुग्रीव श्रूयतां तात क्रोधश्च व्यपनीयतां कारणं येन बाणो अयं स मया न विसर्जितः अलङ्कारेण वेषेण प्रमाणेन गतेन च त्वं च सुग्रीव वाली च सदृशः स्तः परस्परं स्वरेण वर्चसा चैव प्रेक्षितेन च वानर विक्रमेण च वाक्यैश्च व्यक्तिं वां न उपलक्ष्ये न उत्सृजामि महावेगं शरं शत्रु ततो अहं रूपसादृश्यात् मोहितः वानरोत्तम न उत्सृजामि महावेगं शरं शत्रुनिबर्हणं जीवित अन्तकरं घोरं सादृश्यात् तु विशङ्कितः मूलगातो नौ स्यात् हि द्वयोः इति कृतो मया त्वयि वीर विपन्ने हि अज्ञानात् लाघवात् मया मौढ्यं च मम बाल्यं च ज्ञापितं स्यात् कपीश्वर दत्त अभयव वदो नाम पातकं महदद्भुतम् अहं च लक्ष्मणश्चैव सीता च वरवर्णिनी त्वदधीना वयं सर्वे वने अस्मिन् शरणं भवान् तस्माद् युध्यस्व भूयः त्वं मां शङ्किश्च वानर
एतन्मुहूर्ते तु मया पश्य वालिनमाहवे निरस्त इषुणा एकेन चेष्टमानं महीतले अभिज्ञानं कुरुष्व त्वमात्मनः वानरेश्वर येन त्वाम् अभिजानीयां द्वन्द्वयुद्धम् उपागतं गजपुष्पीम् इमां पुल्लाम् उत्पाट्य शुभलक्षणां कुरु लक्ष्मणकण्ठे अस्य सुग्रीवस्य महात्मनः। ततो गिरितटे जाताम् उत्पाट्य कुसुमायुधां लक्ष्मणः गजपुष्पीं तां तस्य कण्ठे विसर्जयत्। स तया शुशुभे श्रीमान् लतया कण्ठसक्तया मालयेव बलाकानां संसन्ध्य इव तोयदः विभ्राजमानः वपुषा रामवाक्यसमाहितः जगाम सह रामेण किष्किन्धां पुनरापसः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 12 सर्गः। सीतारामाभ्यां नमः। 13 सर्गः। ऋष्यमोकात् धर्मात्मा किष्किन्धां लक्ष्मणाग्रजः जगाम सह सुग्रीवः बालिविक्रमपालितां समुद्यम्य महच्चापं रामः काञ्चनभूषितं शरांश्च आदित्यसङ्काशान् गृहीत्वा रणसाधकान् अग्रतस्तु ययौ तस्य राघवस्य महात्मनः सुग्रीवः सह संहतग्रीवः लक्ष्मणश्च महाबलः पृष्ठतो हनुमान् वीरो नलो नीलश्च वीर्यवान् तारश्चैव महातेजा हरियूतपः ते वीक्षमाणा वृक्षांश्च पुष्पभार अवलम्बिनः प्रसन्न अम्बुवहाश्चैव सरितः सागरङ्गमाः कन्दराणि च शैलांश्च निर्दराणि गुहास्तथा शिखराणि च मुख्यानि धरिश्च प्रियदर्शनाः वैडूर्यविमलैः तोयैः पद्मैश्च आकाशकुड्मलैः शोभितान् स जलान् मार्गे तटकान् च अवलोकयन् कारण्डैः सारसैर्हंसैः वञ्जुलैर्जलकुक्कुटैः चक्रवाकैः तथा च अन्यैः शकुनैः प्रतिनादितान् मृदुषष्प अंकुर आहारान् निर्भयान् वनगोचरान् चरतः सर्वतः पश्यन् स्थलीषु हरिणान् स्थितान् तटाकवैरिणश्चापि शुक्लदन्तविभूषितान् घोरान् एकचरान् वन्यान् द्विरदान् कूलगातिनः मत्तान् गिरिधर उत्कृष्टान् पर्वतानिव जङ्गमान् वानरान् द्विरदप्रख्यान् महीरेणुसमुच्चितान् वने वनचरांश्चान्यान् केचरांश्च विहङ्गमान् पश्यन्तः त्वरिताः जग्मुः सुग्रीववशवर्तिनः तेषां तु गच्छतां तत्र त्वरितं रघुनन्दनः द्रुमषण्डवनं दृष्ट्वा रामः सुग्रीवमब्रवीत् एष वेगैव आकाशे वृक्षषण्डः प्रकाशते मेघसङ्गातविपुलः पर्यन्तकदलीवृतः किम् एतत् ज्ञातुमिच्छामि सखे कौतूहलं मम कौतूहल अपनयनं कर्तुमिच्छामि अहं त्वया तस्य तद्वचनं श्रुत्वा राघवस्य महात्मनः गच्छन्येव आचचक्षेऽथ सुग्रीवः तन्महद्वनम् एतद् राघवविस्तीर्णम् आश्रमं श्रमणाशनम् उद्यानवनसम्पन्नं स्वादुमूलफलोदकम् अत्र 7 जना नाम मुनयः संश्रितव्रताः 7 एव आसन् अधशीर्षाः नियतं जलशायिनः 7 रात्रे कृत आहाराः वायुना अचलवासिनः दिवं वर्षशतैः याताः 7 सकलेवराः तेषामेतत् प्रभावेण द्रुमप्राकारसंवृतम् आश्रमं सुदुरादर्शम् अपि स इन्द्रैः सुरासुरैः पक्षिणः वर्जयन्ति एतत् तथा अन्ये वनचारिणः विशन्ति मोहाद्ये अपि अत्र न निवर्तन्ति ते पुनः विभूषणरवाश्च अत्र श्रूयन्ते सकल अक्षराः तौर्यगति स्वनश्चापि गन्धः दिव्यश्च राघव त्रेताग्नयो अपि दीप्यन्ते धूमः हि एष प्रदृश्यते वेष्टयन्निव वृक्षाग्रान् कपोत अङ्गारुणः घनः
एते वृक्षाः प्रकाशन्ते धूमसंसक्तमस्तकाः मेघजालप्रतिच्छन्नाः वैडूर्यगिरेः यथा कुरु प्रणामं धर्मात्मन् तेषामुद्दिश्य राघव लक्ष्मणेन सह भ्रात्रा प्रयतः संहत अञ्जलिः प्रणमन्ति हि ये तेषां ऋषीणां भावितात्मनां न तेषाम् अशुभं किञ्चित् शरीरे नाम विद्यते। ततो रामः सह भ्रात्रा लक्ष्मणेन कृत अञ्जलिः समुद्दिश्य महात्मानः तान् ऋषीन् अभ्यवादयत्। अभिवाद्य च धर्मात्मा रामो बभ्राता च लक्ष्मणः सुग्रीवः वानराश्चैव जग्मतुः सम्मृष्टमानसाः ते गत्वा दूरमध्वानं तस्मात् सप्तजनाश्रमात् ददृशुः तां दुरादर्शां किष्किन्धां वालिपालितां ततस्तु राम अनुज वानराः प्रगृह्य शस्त्राणि उदित उग्रतेजसः पुरीं सुरेश आत्मज वीर्यपालितां वदाय शत्रोः पुनरागतास्तु इह। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 13 सर्गः। सीतारामाभ्यां नमः। 14 सर्गः। सर्वे ते त्वरितं गत्वा किष्किन्धां वालिनः पुरीं वृक्षैः आत्मानमावृत्य व्यतिष्ठन् गहने वने विसार्य सर्वतो दृष्टिं काननप्रियः सुग्रीवः विपुलग्रीवः क्रोधम् आहारयत् भृशम्। ततस्तु निनदं घोरं कृत्वा युद्धाय च आह्वयत् परिवारैः परिवृतः नादैः बिन्दन्निव अम्बरं गर्जन्निव महामेघः वायुवेगपुरःसरः अथ बालार्कसदृशः दृप्तसिंहगतिः ततः दृष्ट्वा रामं क्रियादक्षं सुग्रीवः वाक्यमब्रवीत् हरिवागुरया व्याप्तां तप्तकाञ्चनतोरणाम् प्राप्ता स्म ध्वजयन्त्राढ्यां किष्किन्धां वालिनः पुरीं प्रतिज्ञा या कृता वीर त्वया वालिवदे पुरा सफलां कुरुतां क्षिप्रं लतां कालैव आगतः एवमुक्तस्तु धर्मात्मा सुग्रीवेण स राघवः तमेव उवाच वचनं सुग्रीवं शत्रुसूदनः कृत अभिज्ञानचिह्नः त्वम् अनया गजसाह्वया लक्ष्मणेन समुत्पाट्य येषा कण्ठे कृता तव शोभसे अपि अधिकं वीर लतया कण्ठसक्तया विपरीत इव आकाशे सूर्यः नक्षत्रमालय अद्य वालिसमुत्थं ते भयं वैरं च वानर एकेन अहं प्रमोक्ष्यामि बाणमोक्षेण संयुगे मम दर्शय सुग्रीव वैरिणं भ्रातृरूपिणं वाली विनिहितः यावद्वने पांसुषु चेष्टते यदि दृष्टिपथं प्राप्तः जीवन् स वर्तते ततो दोषेण मागच्छेत् सद्यः गर्हेच्च मां भवान् प्रत्यक्षं सप्तते सालाः मया बाणेन धारिताः तेन अवेहि बलेन अद्य वालिनं निहतं रणे अनृतं न उक्तपूर्वं मे चिरं कृष्णे अपि तिष्ठिता धर्मलोभपरीतेन न च वक्ष्ये कथञ्चन सफलतां च करिष्यामि प्रतिज्ञां जहि सम्भ्रमं प्रसूतकलमक्षेत्रं वर्षेण इव शतक्रतुः तद् आह्वाननिमित्तं च वालिनः हेममालिनः सुग्रीव कुरुतं शब्दं निष्पतेत् येन वानरः जितकाशी जयश्लाघी त्वया च अदर्शितः पुरात् निष्पतिष्यति असङ्गेन वाली स प्रियसंयुगः रिपूणां दर्शितं श्रुत्वा मर्शयन्ति न संयुगे जानन्तः तु स्वकं वीर्यं स्त्रीसमक्षं विशेषतः स तु रामवचः श्रुत्वा सुग्रीवः हेमपिङ्गळः ननर्दक्रूरनादेन विनिर्बिन्दन्निव अम्बरं तत्र शब्देन वित्रस्ताः गावः यान्ति हतप्रभाः राजदोषपरामृष्टाः कुलस्त्रियः इव आकुलाः द्रवन्ति च मृगाः शीघ्रं भग्ना इव रणे हयाः पतन्ति च खगा भूमौ क्षीणपुण्या इव ग्रहाः ततः स जीमूतकृतप्रणादः नादं हि अमुञ्चत् त्वरया प्रतीतः सूर्यात्मजः शौर्यविवृद्धतेजाः सरित्पतिः वा अनिल चञ्चलोर्मिः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 14 सर्गः। सीतारामाभ्यां नमः।
पञ्चदश सर्गः। अथ तस्य निनादं तं सुग्रीवस्य महात्मनः शुश्रावान्तःपुरगतः बाली भ्रातुः अमर्षणः। श्रुत्वा तु तस्य निनदं सर्वभूतप्रकम्पनं मदश्च एकपदे नष्टः क्रोधश्च आपादितः महान्। ततो रोषपरीताङ्गः वाली स कनकप्रभः उपरक्त इव आदित्यः सद्यः निष्प्रभतां गतः। वाली दंशाकरालस्तु क्रोधादीप्त अग्निलोचनः भाति उत्पतितपद्माभः समृणाल इव ह्रदः। शब्दं दुर्मर्शनं श्रुत्वा निष्पपात ततो हरिः वेगेन च पदन्यासैः धारयन् इव मेदिनीम्। तं तु तारा परिष्वज्य स्नेहादर्शित सौहृदा उवाच त्रस्तसम्भ्रान्ता हित उदर्कम् इदं वचः। साधुः क्रोधम् इमं वीरनदीवेगमिवागतं शयानात् उत्थितः काल्यं त्यज भुक्तामिव स्रजं। काल्यमेतेन सङ्ग्रामं करिष्यसि च वानरः वीर ते शत्रुबाहुल्यं फल्गुता वा न विद्यते। सहसा तव निष्क्रामः मम तावत् न रोचते श्रूयतामविदास्यामि यन्निमित्तं निवार्यते। पूर्वमापातितः क्रोधात् स त्वाम् आह्वयते युधि निष्पत्य च निरस्तः ते हन्यमानः दिशो गतः। त्वया तस्य निरस्तस्य पीडितस्य विशेषतः इह एत्य पुनराह्वानं शङ्कां जनयतीव मे। दर्पश्च व्यवसायश्च यादृशस्तस्य नर्ततः निनादस्य च संरम्भः न एतद् अल्पं हि कारणं न असहायम् अहं मन्ये सुग्रीवं तम् इह आगतम् अवष्टब्धसहायश्च यम् आश्रित्य एष गर्जति। प्रकृत्या निपुणश्चैव बुद्धिमांश्चैव वानरः न अपरीक्षितवीर्येण सुग्रीवः सख्यमेष्यति। पूर्वमेव मया वीर श्रुतं कथयतो वचः अङ्गदस्य कुमारस्य वक्ष्यामि अद्य हितं वचः। अङ्गदस्तु कुमारो अयं वनान्तम् उपनिर्गतः प्रवृत्तिः तेन कथिता चारैः आसीत् निवेदिता। अयोध्याधिपतेः पुत्रः शूरौ समरदुर्जयौ इक्ष्वाकूणां कुले जातौ प्रथितौ रामलक्ष्मणौ। सुग्रीवप्रियकामार्थं प्राप्तौ तत्र दुरासदौ सते भ्रातुः हि विख्यातः सहायः रणकर्मणि। रामः परबल अमर्दि युगान्त अग्निरिव उत्थितः निवासवृक्षः साधूनाम् आपन्नानां परागतिः आर्तानां संश्रयश्चैव यशश्च एकभाजनं ज्ञानविज्ञानसम्पन्नः निदेशे निरतः पितुः। धातूनामिव शैलेन्द्रः गुणानामाकरो महान् तत्क्षमः न विरोधः ते सहतेन महात्मना। दुर्जयेन अप्रमेयेन रामेण रणकर्मसु शूर वक्ष्यामि ते किञ्चित् न च इच्छामि अभ्यसूयितुं। श्रूयतां क्रियतां चैव तव वक्ष्यामि यद्हितं यव्वराज्येन सुग्रीवं तूर्णं साधु अभिषेचय। विग्रहं मा कथा वीर भ्रात्रा राजन्यभियसा अहं हि ते क्षमं मन्ये तेन रामेण सौहृदं। सुग्रीवेण च सम्प्रीतं वैरमुत्सृज्य दूरतः लालनीयः हि ते भ्राता यवीयान् एष वानरः। तत्र वा सन्निहस्तः वा सर्वथा बन्धुरेव ते न हि तेन समं बन्धुं भुवि पश्यामि कञ्चन। दानमानादिसत्कारैः कुरुष्व प्रत्यनन्तरं वैरमेतत् समुत्सृज्य तव पार्श्वे स तिष्ठतु। सुग्रीवः विपुलग्रीवः महाबन्धुः मतस्तव भ्रातृसौहृदमालम्ब्य न अन्या गतिः इह अस्ति ते। यदि मे मत्प्रियं कार्यं यदि च अवैषि मां हितां याच्यमानः प्रियत्वेन साधुवाक्यं कुरुष्व मे। प्रसीदपत्यं शृणुजल्पितं हि मे न रोषमेव अनुविदातुम् अर्हसि। क्षमो हि ते कौशलराजसूनुना न विग्रहः शक्रसमानतेजसा। तदा हिताराहितमेव वाक्यं तं बालिनं पत्यमिदं बभाषे न रोचते तद्वचनं हितस्य काल अभिपन्नस्य विनाशकाले। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे पञ्चदश सर्गः। सीतारामाभ्यां नमः। षोडश सर्गः। तामेवं ब्रुवतीं तारां ताराधिपनिभाननां वाली निर्वर्तयामास वचनं च इदमब्रवीत्। गर्जतो अस्य सुसंरब्धं भ्रातुः शत्रोः विशेषतः मर्शयिष्यामि केनापि कारणेन वरानने। अदर्शितानां शूराणां समरेषु अनिवर्तिनां
दर्शन अमर्षणं बीरु मरणात् अतिरिच्यते सोढुं न च समर्थो अहं युद्धकामस्य संयुगे सुग्रीवस्य च संरम्भं हीनग्रीवस्य गर्जितं न च कार्यः विषादः ते राघवं प्रति मत्कृते धर्मज्ञश्च कृतज्ञश्च कथं पापं करिष्यति निर्वर्तस्व सहस्त्रीभिः कथं भूयः अनुगच्छसि सौहृदं दर्शितं तावत् मयि भक्तिः त्वया कृता प्रतियोत्स्यामि अहं गत्वा सुग्रीवं जहि सम्भ्रमं दर्पं च अस्य विनेष्यामि न च प्राणैः वियोक्ष्यते अहं हि आजिस्थितस्य अस्य करिष्यामि यदीप्सितं वृक्षैः मुष्टिप्रहारैश्च पीडितः प्रतियास्यति न मे गर्वितम् आयस्तं सहिष्यति दुरात्मवान् कृतं तारे सहायत्वं दर्शितं सौहृदं मयि शापिता असि मम प्राणैः निवर्तस्व जनेन च अलं जित्वा निवर्तिष्ये तम् अहं भ्रातरं रणे तं तोतारा परिष्वज्य वालिनं प्रियवादिनी चकार रुदति मन्दं दक्षिणा सा प्रदक्षिणं ततः स्वस्ति अयनं कृत्वा मन्त्रवित् विजयैषिणी अन्तःपुरं सहस्त्रीभिः प्रविष्टा शोकमोहिता प्रविष्टायां तु तारायां सहस्त्रीभिः स्वम् आलयं नगर्या निर्ययौ क्रुद्धः महासर्प इव श्वसन् स निःश्वस्य महारोषः वाली परमवेगवान् सर्वतः चारयन् दृष्टिं शत्रुदर्शनकाङ्क्षया स ददर्श ततः श्रीमान् सुग्रीवं हेमपिङ्गलं सुसंवीतम् अवष्टब्दं दीप्यमानम् इव अनलं तं स दृष्ट्वा महाबाहुः सुग्रीवं पर्यवस्थितं गाढं परिददे वासः वाली परमकोपनः स बाली गाढसंवीतः मुष्टिमुद्यम्य वीर्यवान् सुग्रीवं एव अभिमुखः ययौ योद्धुं कृतक्षणः श्लिष्टं मुष्टिं समुद्यम्य संरब्धतरम् आगतः सुग्रीवो अपि सम् उद्दिश्य वालिनं हेममालिनं तं बाली क्रोधतां राक्षः सुग्रीवं रणकोविदम् आपतन्तं महावेगम् इदं वचनमब्रवीत् एष मुष्टिः महान् बद्धः गाढः सुनियत अङ्गुलिः मया वेगविमुक्तः ते प्राणान् आधाय यास्यति एवमुक्तस्तु सुग्रीवः क्रुद्धः वालिनमब्रवीत् तव च एष हरन् प्राणान् मुष्टिः प्राततो मूर्धनि ताडितस्तेन तं क्रुद्धः समभिक्रम्य वेगतः अभवत् शोणित उद्घारी स आपीड इव पर्वतः सुग्रीवेण तु निःशङ्कं सालमुत्पाट्य तेजसा गोत्रेषु अभिहतः बाली वज्रेण इव महागिरिः स तु वृक्षेण निर्भग्नः सालताडनविह्वलः गुरुभारभर आक्रान्ता नौः सार्थ इव सागरे तौ भीमबलविक्रान्तौ सुपर्णसमवेगितौ प्रवृद्धौ घोरवपुषौ चन्द्रसूर्यौ इव अम्बरे परस्परम् अमित्रघ्नौ छिद्र अन्वेषणतत्परौ ततो अवर्धत वाली तु बलवीर्यसमन्वितः सूर्यपुत्रः महावीर्यः सुग्रीवः परिहीयथ वालिना भग्नदर्पस्तु सुग्रीवः मन्दविक्रमः वालिनं प्रति स अमर्षः दर्शयामास राघवं वृक्षैः स शाकैः शिखरैः वज्रकोटिनिभैः नखैः मुष्टिभिः जानुभिः पद्भिः बाहुभिश्च पुनः पुनः तयोः युद्धम् अभूद्घोरं वृत्रवासवयोरिव तौ शोणिताक्तौ युध्येथां वानरवनचारिणौ मेघौ इव महाशब्दैः तर्जमानौ परस्परं हीयमानं अतापश्यत् सुग्रीवं वानरेश्वरं प्रेक्षमाणं दिशश्चैव राघवः स मुहुर्मुहुः ततो रामः महातेजा आर्तं दृष्ट्वा हरीश्वरं स शरं वीक्षते वीरः वालिनः वधकाङ्क्षया ततो धनुषी सन्धाय शरम् आशीविशोपमं पूरयामास तच्छापं कालचक्रमिव अन्तकः तस्य जातलघोषेण त्रस्ताः पत्ररथेश्वराः प्रदुद्रुवुः मृगाश्चैव युगान्त इव मोहिताः मुक्तस्थो वज्रनिर्घोषः प्रदीप्त अशनिसन्निभः राघवेण महाबाणः वालिवक्षसि पातितः ततक्तेन महातेजाः वीर्ययुक्तः कपीश्वरः वेगेन अभिहतः वाली निपपातमहीतले इन्द्रध्वज इव उद्धूतः पौर्णमास्यां महीतले आश्वयुक् समये मासी
गतश्रीकः विचेतनः बाष्पसमृद्धकण्ठस्थो वाली च आर्तस्वरः शनैः नरोत्तमः कालयुगान्तक उपमं शरोत्तमं काञ्चनरूप्यभूषितं ससर्जदीप्तं तम् अमित्रमर्दनं स धूमम् अग्निं मुखतः यदाहरः अत उच्छितः शोणिततोयविस्रवैः सुपुष्पित अशोक इव अनिल उद्धतः विचेतनः वासवसूनुः आहवे प्रभ्रंशित इन्द्रध्वजवत् क्षितिं गतः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे षोडश सर्गः। सीतारामाभ्यां नमः। सप्तदश सर्गः। ततः शरेण अभिहतः रामेण रणकर्कशः पपात सहसा वाली निकृत्त इव पादपः स भूमौ न्यस्त सर्वाङ्गः तप्तकाञ्चनभूषणः अपतद्देवराजस्य मुक्तरश्मिरिव ध्वजः अस्मिन् निपतिते भूमौ हर्यरुक्षाणां गणेश्वरे नष्टचन्द्रमिव व्योमः न विराजत मेदिनी भूमौ निपतितस्यापि तस्य देहं महात्मनः न श्रीः जहाति न प्राणाः न तेजो न पराक्रमः शक्रदत्तावरामाला काञ्चनीरत्नभूषिता ददार हरिमुख्यस्य प्राणान् तेजः श्रियं च सा तया मालया वीरः हैमया हरियुतपः सन्ध्यानुगतपर्यन्तः भयोदर इव अभवत् तस्य माला च देहश्च मर्मगाती च यः शरः त्रिधा इव रचिता लक्ष्मीः पतितस्यापि शोभने तदास्त्रं तस्य वीरस्य स्वर्गमार्ग प्रभावनं रामबाणासन क्षिप्तम् आवहत् परमां गतिं तं तथा पतितं सङ्ख्ये गत अर्चिषम् इव अनलं ययातिमिव पुण्यान्ते देवलोकात् इहच्युतम् आदित्यमिव कालेन युगान्ते भुवि पातितं महेन्द्रमिव दुर्दर्शम् उपेन्द्रमिव दुस्सहं महेन्द्रपुत्रं पातितं वालिनं हेममालिनं व्यूढ उरस्कं महाबाहुं दीप्त हास्यं हरिलोचनं लक्ष्मण अनुचरः रामः ददर्श उपससर्प च तं तथा पतितं वीरं गत अर्चिषम् इव अनलं बहुमान्य च तं वीरं वीक्षमाणं शनैरिव उपयातौ महावीर्यौ भ्रातरौ रामलक्ष्मणौ तं दृष्ट्वा राघवं वाली लक्ष्मणं च महाबलम् अब्रवीत् परुषं वाक्यं प्रश्रितं धर्मसंहितं स भूमौ अल्पतेजः असुः निहतः नष्टचेतनः अर्थसंहितया वाचा गर्वितं रणगर्वितं त्वं नराधिपतेः पुत्रः प्रतितः प्रियदर्शनः परामुखवधं कृत्वा को अत्र प्राप्तः त्वया गुणः यदहं युद्धसंरब्धः त्वत्कृते निधनं गतः कुलीनः सत्त्वसम्पन्नः तेजस्वी चरितव्रतः रामः करुणवेदी च प्रजानां च हिते रतः स अनुक्रोशः महोत्साहः समयज्ञः दृढव्रतः इत्येतत् सर्वभूतानि कथयन्ति यशो भुवि दमः क्षमा धर्मः धृतिः सत्यं पराक्रमः पार्थिवानां गुणाः राजन् दण्डश्चापि अपकारिषु तान् गुणान् सम्प्रदार्य अहम् अग्रयं च अभिजनं तव तारया प्रतिषिद्धः सन् सुग्रीवेण समागतः न मामन्येन संरब्धं प्रमत्तं वेद्धुमर्हसि इति मे बुद्धिः उत्पन्ना बभूव अदर्शने तव सत्वां विनिहत आत्मानं धर्मध्वजम् अधार्मिकं जाने पापसम् आचारं तृणैः कूपमिव आवृतं सतां वेषधरं पापं प्रच्छन्नमिव पावकं न अहं त्वाम् अभिजानामि धर्मच्छद्मा अभिसंवृतं विषये वा पुरे वा ते यदा पापं करोमि अहं न च त्वाम् अवजाने अहं कस्मात् तं हंसि आखिल्बिषं फलमूल अशनं नित्यं वानरं वनगोचरं मामिह अप्रतियुध्यन्तम् अन्येन च समागतं त्वं नराधिपतेः पुत्रः प्रतीतः प्रियदर्शनः लिङ्गमपि अस्ति ते राजन् दृश्यते धर्मसंहितं कः क्षत्रियकुले जातः श्रुतवान् नष्टसंशयः धर्मलिङ्गप्रतिच्छन्नः क्रूरं कर्म समाचरेत् त्वं राघवकुले जातः धर्मवान् इति विश्रुतः भव्यरूपेण किमर्थं परिधावसे सामदानं क्षमाधर्मः सत्यं धृति पराक्रमौ पार्थिवानां गुणाः राजन् दण्डश्चापि अपकारिषु वयं वनचरा राम
मृगाः मूलफल अशिनः एषा प्रकृतिः अस्माकं पुरुषः त्वं नरेश्वर भूमिः हिरण्यं रूपं च विग्रहे कारणानि च तत्र कस्ते वने लोभः मदीयेषु फलेषु वा नयश्च विनयश्च उभौ निग्रह अनुग्रहौ अपि राजवृत्तिः असङ्कीर्णाः न नृपाः कामवृत्तयः त्वं तु कामप्रधानश्च कोपनश्च अनवस्थितः राजवृत्तेषु सङ्कीर्णः शरासनपरायणः न ते अस्ति अपचितिः धर्मे न अर्थे बुद्धिः अवस्थिता इन्द्रियैः कामवृत्तः सङ्कृष्यसे मनुजेश्वर हत्वा बाणेन काकुस्थ मामिह अनपराधिनं किं वक्षसि सतां मध्ये कर्म कृत्वा जुगुप्सितं राजः ब्रह्मः चोरः प्राणिवधे रतः नास्तिकः परिवेता च सर्वे निरयगामिनः सूचकश्च कदर्यश्च मित्रग्रह गुरुतल्पगः लोकं पापात्मनां ये ते गच्छन्ते न अत्र संशयः अधार्यं चर्म मे सद्भि रोमाणि अस्ति च वर्जितम् अभक्षयाणि च मांसानि त्वद्विदैः धर्मचारिभिः पञ्चनकाः भक्ष्याः ब्रह्मक्षत्रेण एव राघव शाल्यकः श्वाविदः गोदा शशः कूर्मश्च पञ्चमः चर्म च अस्ति च मे राम न स्पृशन्ति मनीषिणः अभक्ष्याणि च मांसानि सो अहं पञ्चनकः हतः धारया वाक्यमुक्तो अहं सत्यं सर्वज्ञाहितं तद् अतिक्रम्य मोहेन कालस्य वशमागतः त्वया नाथेन काकुस्थ न सनाथा वसुन्धरा प्रमदाशीलसम्पूर्णा पत्या इव च विधर्मणा षटः नैकृतिकः क्षुद्रः मिथ्या प्रश्रितमानसः कथं दशरथेन त्वं जातः पापः महात्मना छिन्नचारित्र्यकक्ष्येण सतां धर्म अतिवर्तिना त्यक्तधर्म अंकुशेन अहं निगतः रामहस्तिना अशुभं चापि अयुक्तं च सतां चैव विगर्हितं वक्षसे च ईदृशं कृत्वा सद्भिः सह समागतः उदासीनेषु यो अस्मासु विक्रमो अयं प्रकाशितः अपकारिषु ते राम न एवं पश्यामि विक्रमं दृश्यमानस्तु युध्येथा मया युधि नृपात्मज अद्य वैव स्वतं देवं पश्येहे त्वं निगतः मया त्वया अदृश्येन तुरणे निगतो अहं दुरासतः प्रसुप्तः पन्नगेन एव नरः पापवशं गतः सुग्रीवप्रियकामेन यदहं निगतः त्वया मामेव यदि पूर्वं त्वं एतदर्थम् अचोदयः मैथिलीम् अहमेक अह्ना तव च आनीतवान् भवेः राक्षसं च दुरात्मानं तव भार्या अपहारिणं कण्ठे बद्ध्वा प्रदध्यां ते अनिहितं रावणं रणे न्यस्तां सागरतोये वा पाताले वापि मैथिलीम् आनयेयं तव आदेशात् श्वेताम् अश्वतरीमिव युक्तं यत्प्राप्नुयाद् राज्यं सुग्रीवः स्वर्गते मयि अयुक्तं यद् अधर्मेण त्वया अहं निगतः रणे कामम् एवं विधः लोकः कालेन विनियुज्यते क्षमं च चेत् भवता प्राप्तम् उत्तरं साधु चिन्त्यताम् इत्येवमुक्त्वा परिशुष्कवत्रः शर अभिघातात् व्यथितः महात्मा समीक्ष्य रामं रविसन्निकाशं तूष्णीं बभौ वानरराजसूनुः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 17 सर्गः सीतारामाभ्यां नमः 18 सर्गः इत्युक्तः प्रश्रितं वाक्यं धर्मार्थसहितं हितं परुषं वालिना रामः निगतेन च विचेतसा तं निष्प्रभम् इव आदित्यं मुक्ततोयम् इव अम्बुदम् उक्तवाक्यं हरिश्रेष्ठम् उपशान्तम् इव अनलं धर्मार्थगुणसम्पन्नं हरीश्वरम् अनुत्तमम् अधिक्षिप्तः तदा रामः पश्चाद्बालिनमब्रवीत् धर्मम् अर्थं च कामं च समयं चापि लौकिकम् अविज्ञाय कथं बाल्यात् माम् इह अद्य विगर्हसे अपृष्ट्वा बुद्धिसम्पन्नान् वृद्धान् आचार्यसम्मतान् सौम्य वानरचापल्यात् त्वं मां वक्तुमिह इच्छसि इक्ष्वाकूणाम् इयं भूमिः स शैलवनकानना मृगपक्षी मनुष्याणां निग्रह अनुग्रहेषु अपि तां पालयति धर्मात्मा भरतः सत्यवान् रुजुः धर्मार्थ
धर्मकामार्थतत्त्वज्ञः निग्रह अनुग्रहे रतः नयश्च विनयश्च उभौ यस्मिन् सत्यं च सुस्थितं विक्रमश्च यदा दृष्टः स राजा देशकालवित् तस्य धर्मकृत आदेशाः वयम् अन्ये च पार्थिवाः चरामः वसुधां कृष्णां धर्मसन्तानम् इच्छवः तस्मिन् नृपतिशार्दूले भरते धर्मवत्सले पालयति अखिलां पृथ्वीं कः चरेद् धर्मविप्रियं ते वयं मार्गविभ्रष्टं स्वधर्मे परमे स्थिताः भरत आज्ञां पुरस्कृत्य निगृह्णीमः तथा यथाविधि त्वं तु संक्लिष्टधर्मश्च कर्मणा च विगर्हितः कामतन्त्रप्रधानश्च न स्थितः राजवर्त्मनि ज्येष्ठः भ्राता पिता वापि यश्च विद्यां प्रयच्छति त्रयः ते पितरः ज्ञेयाः धर्मे च पतिवर्तिनः यवीयान् आत्मनः पुत्रः शिष्यश्चापि गुणोदितः पुत्रवत्ते त्रयश्चिन्त्या धर्मश्च एव अत्र कारणं सूक्ष्मः परमदुर्ज्ञेयः सतां धर्मः प्लवङ्गः हृदिस्थः सर्वभूतानाम् आत्मा वेद शुभाशुभं चपलैः सार्धं वानरैः अकृतात्म जाति अंध इव जाति अंधैः मंत्रयन् प्रेचसे नु किम् अहं तु व्यक्ताम् अस्य वचनस्य ब्रवीमि ते न हि मां केवलं रोषात् त्वं विगर्हितुम् अर्हसि तत् एतत् कारणं पश्य यदर्थं त्वं मया हतः भ्रातुः वर्तसि भार्यायां त्यक्त्वा धर्मं सनातनम् अस्य त्वं धर्माणस्य सुग्रीवस्य महात्मनः रुमायां वर्तसे कामा स्नुषायां पापकर्मकृत् तद्व्यतीतस्य ते धर्मात् कामवृत्तस्य वानर भ्रातृभार्या अभिमर्शे अस्मिन् दण्डो अयं प्रतिपादितः न हि लोकविरुद्धस्य लोकवृत्तात् अपेयुषः दण्डात् अन्यत्र पश्यामि निग्रहं हर्युतप न च ते मर्शये पापं क्षत्रियो अहं कुल उद्गतः औरसीं भगिनीं वापि भार्यां वापि अनुजस्य च यः प्रचरेत नरः कामा तस्य दण्डो वधः स्मृतः वरदस्तु महीपालः वयं तु आदेशवर्तिनः त्वं च धर्मात् अतिक्रान्तः कथं शक्यम् उपेक्षितुं गुरुधर्मव्यतिक्रान्तं प्राज्ञः धर्मेण पालयन् भरतः कामयुक्तानां निग्रहे पर्यवस्थितः वयं तु भरत आदेशात् अवधिं कृत्वा हरीश्वर तद्विदान् भिन्नमर्यादान् निग्रहीतुं व्यवस्थिताः सुग्रीवेण च मे शक्यं लक्ष्मणेन यथा तथा धारराज्यनिमित्तं च निःश्रेयस्करः स मे प्रतिज्ञा च मया दत्ता तदा वानरसन्निधौ प्रतिज्ञा च कथं शक्या मद्विदेन अनवेक्षितुं तद्येभिः कारणैः सर्वैः महद्भिः धर्मसंश्रितैः शासनं तव यद् युक्तं तद् भवान् अनुमन्यतां सर्वथा धर्म इत्येव द्रष्टव्यः तव निग्रहः वयस्यस्य उपकर्तव्यं धर्ममेव अनुपश्यता शक्यं त्वया अपि तत्कार्यं धर्ममेव अनुवर्तता श्रूयते मनुना गीतौ श्लोकौ चारित्रवत्सलौ गृहीतौ धर्मकुशलैः तथा तच्चरितं मया राजभिः धृतदण्डाश्च कृत्वा पापानि मानवाः निर्मलाः स्वर्गमायान्ति सन्तः सुकृतिनः यथा शासनात् वापि मोक्षात् वा स्तेनः पापात् प्रमुच्यते राजा तु अशासन् पापस्य तद् अवाप्नोति किल्बिषम् आर्येण मम मान्दात्रा व्यसनं घोरमीप्सितं श्रमणेन कृते पापे यदा पापं कृतं त्वया अन्यैः अपि कृतं पापं प्रमत्तैः वसुधाधिपैः प्रायश्चित्तं च कुर्वन्ति तेन तत् शाम्यते रजः तद् अलं परितापेन धर्मतः परिकल्पितः वदः वानरशार्दूल न वयं स्ववशे स्थिताः शृणु चापि अपरं भूयः कारणं हरिपुङ्गव तच्छ्रुत्वा हि महद्वीर न मन्युं कर्तुम् अर्हसि न मे तत्र मनस्तापः न मन्युः हरिपुङ्गव वागुराभिश्च पाशैश्च कूटैश्च विविधैः नराः प्रतिच्छन्नाश्च दृश्याश्च गृह्णन्ति सुबहून् मृगान् प्रधावितान् वा वित्रस्तान् विस्त्रब्धान् अतिविष्टितान्
अप्रमत्तान् वानराः मांस अशिनः भृशं विद्यन्ति विमुखांश्चापि न च दोषो अत्र विद्यते यान्ति राजस्य च अत्र मृगयां धर्मकोविदाः तस्मात् त्वं निहतः युद्धे मया बाणेन वानर अयुध्यन् प्रतियुध्यन् वा यस्मात् शाखा मृगो हि असि दुर्बलस्य च धर्मस्य जीवितस्य शुभस्य च राजानः वानरश्रेष्ठ प्रदातारः न संशयः तान्न हिंस्यात् च आक्रोशेत् न आक्षिपेत् न अप्रियं वदेत् देवाः मानुषरूपेण चरन्ति एते महीतले त्वं तु धर्मम् अविज्ञाय केवलं रोषमास्थितः विदूषयसि मां धर्मे पितृपैतामहे स्थितम् एवमुक्तस्तु रामेण वाली प्रव्यथितः भृशं न दोषं राघवे दद्यौ धर्मे अधिगत निश्चयः प्रत्युवाच ततो रामं प्राञ्जलिर्वानरेश्वरः यत् त्वम् आथ नरेश्रेष्ठ तथैव न संशयः प्रतिवक्तुं प्रकृष्टे हि न अपकृष्टः तु शक्नुयात् यद् अयुक्तं मया पूर्वं प्रमादात् वाक्यम् अप्रियं तत्रापि खलु मे दोषं कर्तुं नार्हसि राघव त्वं हि दृष्ट अर्थतत्त्वज्ञः प्रजानां च हिते रतः कार्यकारणसिद्धौ च प्रसन्ना बुद्धिः अव्यया मामपि अवगतं धर्मात् व्यतिक्रान्त पुरस्कृतं धर्मसंहितया वाचा धर्मज्ञ परिपालय बाष्पसमृद्धकण्ठस्तु वाली स अर्थरवः शनैः उवाच रामं सम्प्रेक्ष्य पङ्खलग्न इव द्विपः न च आत्मानम् अहं शोचे न तारां नापि बान्धवान् यथा पुत्रं गुणज्येष्ठम् अङ्गदं कनक अङ्गदं स मम अदर्शनात् दीनः बाल्यात् प्रभृति लालितः तटाक इव पीताम्बुः उपशोषं गमिष्यति बालश्च अकृतबुद्धिश्च एकपुत्रश्च मे प्रियः तारेयः राम भवता रक्षणीयः महाबलः सुग्रीवे च अङ्गदे चैव विदत्स्व मति उत्तमां त्वं हि गोप्ता च शास्ता च कार्य अकार्यविधौ स्थितः या ते नरपते वृत्तिः भरते लक्ष्मणे च या सुग्रीवे च अङ्गदे राजन् तां चिन्तयितुम् अर्हसि मद्दोषकृतदोषां तां यथा तारां तपस्विनी सुग्रीवः न अवमन्येत तथा अवस्थातुम् अर्हसि त्वया हि अनुगृहीतेन शक्यं राज्यम् उपासितुं त्वद्वशे वर्तमानेन तव चित्त अनुवर्तिना शक्यं दिवं च अर्जयितुं वसुधां चापि शासितुं ततः अहं वदमाकाङ्क्षन् वार्यमाणो अपि तारया सुग्रीवेण सह भ्रात्रा द्वन्द्वयुद्धम् उपागतः इत्युक्त्वा वानरः रामं विरराम हरीश्वरः स तम् आश्वासयत् रामः वालिनं व्यक्तदर्शनं साधुसम्मतया वाचा धर्मतत्त्व अर्थयुक्तया न सन्तापः त्वया कार्यं एतदर्थं प्लवङ्गम न वयं भवता चिन्त्या न अपि आत्मा हरिसत्तम वयं भवत् विशेषेण धर्मतः कृतनिश्चयाः दण्ड्ये यः पातये दण्डं दण्ड्यः यश्चापि दण्ड्यते कार्यकारणसिद्धार्थौ उभौ तौ न अवसीदतः तद्भवान् दण्डसंयोगा तस्मात् विगतकल्मषः गतः स्वां प्रकृतिं धर्म्यां दण्डदिष्ठेन वर्त्मना त्यज शोकं च मोहं च भयं च हृदये स्थितं त्वया विधानं हरि अग्र्य न शक्यम् अतिवर्तितुम् त्वया विधानं हरिः अग्र्यः न शक्यम् अतिवर्तितुं यथा त्वयि अङ्गदः नित्यं वर्तते वानरेश्वर तथा वर्तेत सुग्रीवे मयि चापि न संशयः स तस्य वाक्यं मधुरं महात्मनः समाहितं धर्मपथ अनुवर्तितं निशम्य रामस्य रणौ अमर्दिनः वचः सुयुक्तं निजगादवानरः शर अभितप्तेन विचेतसा मया प्रभाषितः त्वं यद् अजानता विभो इदं महेन्द्र उपम भीमविक्रम प्रसादितः त्वं क्षम मे नरेश्वर इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 18 सर्गः सीतारामाभ्यां नमः 19 सर्गः स वानरमहाराजः शयानः शरपीडितः प्रत्युक्तः हेतुमद्वाक्यैः न उत्तरं प्रत्यपद्यत अश्मभिः परिभिन्न अङ्गः पादपैः आहतो भृशं रामबाणेन च आक्रान्तः जीवितान्ते मुमोहसः तं भार्या
बाणमोक्षेण रामदत्तेन संयुगे हतं प्लवगशार्दूलं ताराशुश्रावमालिनं सा स पुत्र अप्रियं श्रुत्वा वदं भर्तुः सुदारुणं निष्पपात वृषं तस्मात् उद्विग्ना गिरिकन्दरात् ये तु अङ्गदप्रवीराः वानराहि महाबलाः ते स कार्मुकम् आलोक्य रामं त्रस्ताः प्रदुद्रुवुः साददर्श ततस्त्रस्तान् हरीन् आपततः द्रुतं यथा यूथाद्येव परिभ्रष्टान् मृगान् निहतयूथपान् तानुवाच समासाद्य दुःखिता सती रामवित्रासितान् सर्वान् अनुबद्धान् इषुभिः वानराः राजसिंहस्य यस्य यूयं पुरस्सराः तां विहाय सुवित्रस्ताः कस्माद्रवत दुर्गताः राजहेतोः सचेत् भ्रात्रा क्रूरेण पातितः रामेण प्रगितैः दूरात् मार्गणैः दूरपातिभिः कपिपत्न्या वचः श्रुत्वा कपयः कामरूपिणः प्राप्तकालम् अवश्लिष्टम् ऊचुः वचनम् अङ्गनां जीवपुत्रे निवर्तस्व पुत्रं रक्षस्व च अङ्गदम् अन्तकः रामरूपेण हत्वा नयति वालिनं क्षिप्तान् वृक्षान् समाविद्य विपुलाश्च तथा शिलाः वाली वज्रसमैः बाणैः वज्रेण इव निपातितः अभिभूतम् इदं सर्वं विद्रुतं वानरं बलम् अस्मिन् प्लवगशार्दूले हते शक्रसमप्रभे रक्ष्यतां नगरी शूरैः अङ्गदश्च अभिषिच्यतां पदस्थं वालिनः पुत्रं भजिष्यन्ति प्लवङ्गमाः अथवा रुचितं स्थानम् इह ते रुचिर आनने आविशन्ति च दुर्गाणि क्षिप्रम् अद्यैव वानराः भार्याः सखभार्याश्च सन्ति अत्र वनचारिणः लुब्धेभ्यः विप्रलुब्धेभ्यः तेभ्यः न सुमहद्भयम् अल्प अन्तरगतानां तु श्रुत्वा वचनमङ्गना आत्मनः प्रतिरूपं सा बभाषे चारुहासिनी पुत्रेण मम किं कार्यं राज्येनापि किम् आत्मना कपिसिंहे महाभागे तस्मिन् भर्तरि नश्यति पादमूलं गमिष्यामि तस्य एव अहं महात्मनः यो असौ रामप्रयुक्तेन शरेण विनिपातितः एवमुक्त्वा प्रदिग्राव रुदति शोकमूर्छिता शिरश्च उरश्च बाहुभ्यां दुःखेन सम् अभिघ्नति सा व्रजन्ति ददर्श अथ पतिं निपतितं भुवि हन्तारं दानवेन्द्राणां समरेषु अनिवर्तिनां क्षेप्तारं पर्वतेन्द्राणां वज्राणामिव वासवं महावातसमाविष्टं महामेघओघनिस्वनं शक्रतुल्यपराक्रान्तं दृष्ट्वा इव उपरतं गणम् नर्दन्तं नर्दथां भीमं शूरं शूरेण पातितं शार्दूलेन आमिषस्य अर्थे मृगराजम् इव आहतम् अर्चितं सर्वलोकस्य स पताकं स वेदिकं नागहेतोः सुपर्णेन चैत्यम् उन्मथितं यथा अवष्टभ्य तिष्ठन्तं ददर्श धनुः ऊर्जितं रामं रामानुजं चैव भर्तुश्चैव तदा अनुजं तान् अतीत्य समासाद्य भर्तारं निहतं रणे समीक्ष्य व्यथिता भूमौ सम्भ्रान्ता निपपातः सुप्ता इव पुनरुत्थाय आर्यपुत्र इति वादिनी रुरोध सा पतिं दृष्ट्वा सम्भीतं मृत्युधामभिः तामवेक्ष्य तु सुग्रीवः क्रोशन्तीं कुररीमिव विषादमगमत् कष्टं दृष्ट्वा च गदम् आगतम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 19 सर्गः सीतारामाभ्यां नमः। 20 सर्गः रामचापविसृष्टेन शरेण अन्तकरेण तं दृष्ट्वा विनिहितं भूमौ ताराधिप आनना सा समासाद्य भर्तारं पर्यश्वजत भामिनी इषुणा अभिहतं दृष्ट्वा वालिनं कुञ्जरोपमं वानरं पर्वतेन्द्राभं शोकसन्तप्तमानसा तारातर्मिव उन्मूलं देवयत आतुरा रणे दारुणविक्रान्त प्रवीर प्लवताम्बर किम् इदानीं पुरोभागाम् अद्य त्वं न अभिभाषसे उत्तिष्ठ हर्षार्दूल भजस्व शयनोत्तमं न एवं विदाः शेरते हि भूमौ नृपतिसत्तमाः अतीव खलु ते कान्ता वसुधाधिप गतासुर अपि तां गात्रैः मां विहाय निषेवसे व्यक्तम् अद्य त्वया वीर धर्मतः सम्प्रवर्तता किष्किन्ध इव पुरीरम्या स्वर्गमार्गे
विनिर्मिता यानि अस्माभिः त्वया सार्धं वनेषु मधुगन्धिषु विकृतानि त्वया काले तेषाम् उपरमः कृतः निरानन्दा निराशा अहं निमग्ना शोकसागरे त्वयि पञ्चत्वमापन्ने महायूतपयूतपे हृदयं सुस्थितं मह्यं दृष्ट्वा निपतितं भुवि यन्न शोकाभिसन्तप्तां स्फुटते अद्य सहस्रदा सुग्रीवस्य त्वया भार्या हृता स च विवासितः तस्य त्वया व्युष्टिः प्राप्ता इयं प्लवगाधिप निःश्रेयसपरामोहा त्वया च अहं विगर्हिता एषा अब्रुवं हितं वाक्यं वानरेन्द्र हितैषिणी रूपयौवनदृप्तानां दक्षिणानां च मानद नूनम् अप्सरसाम् आर्य चित्तानि प्रमतिष्यसि कालः निःशंशयो नूनं जीवितान्तकरः तव बलाद् येन अवपन्नो असि सुग्रीवस्य अवशः वशम् अस्ताने वालिनं हत्वा युध्यमानं परेण च न सन्तप्यति काकुत्स्थः कृत्वा कर्मसु गर्हितं वैधव्यं शोकसन्तापं कृपणा अकृपणा सती दुःख उपचिता पूर्वं वर्तयिष्यामि अनाथवत् लालितश्च अङ्गदः वीरः सुकुमारः सुख उचितः वत्स्यते कामवस्थां मे पितृभ्य क्रोधमूर्छिते कुरुष्व पितरं पुत्र सुदृष्टं धर्मवत्सलं दुर्लभं दर्शनं तस्य तव वत्स भविष्यति समाश्वासय पुत्रं त्वं सन्देशं सन्दिशस्व मे मूर्ध्नि च एनं समाघ्राय प्रवासं प्रस्थितः हि असि रामेण हि महत्कर्म कृतं त्वाम् अभिनिघ्नता आनृण्यं तु गतं तस्य सुग्रीवस्य प्रतिश्रवे सकामः भव सुग्रीव रुमां त्वं प्रतिपत्स्यसे भुङ्क्ष्व राज्यम् अनुद्विग्नः शस्तः भ्राता रिपुः तव किं मामेवं प्रलपतीं प्रियां त्वं न अभिभाषसे इमाः पश्य वरा बह्व्यः भार्याः ते वानरेश्वर तस्या विलपितं श्रुत्वा वानर्यः सर्वतश्च ताः परिगृह्य अङ्गदं दीना दुःखार्ता प्रतिचुक्रुषुः किमङ्गदं स अङ्गदवीरबाहो विहाय यातो असि चिरं प्रवासं न युक्तमेवं गुणसन्निकृष्टं विहाय पुत्रं प्रियचारुवेषं यदि अप्रियं किञ्चित् असम्प्रदार्यं कृतं मया स्यात् तव हि दीर्घबाहो क्षमस्व मे तद् हरिवंशनाथ व्रजामि मूर्ध्ना तव वीरपादौ तदा तु तारा करुणं रुदन्ते भर्तुः समीपे सहवानरीभिः व्यवस्यत प्रायम् अनिन्द्यवर्णा उपोपवेष्टुं भुवि यत्र वाली इतिहासे रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 20 सर्गः सीतारामाभ्यां नमः।